जय माँ कुलदेवी। कुलदेवी रक्षा कवच एक दिव्य कवच है जो साधक को हर दिशा से सुरक्षा प्रदान करता है। जब जीवन में कुलदोष, पितृदोष, रोग शोक या अनजाने संकट घेरते हैं, तब कुलदेवी का स्मरण अटूट ढाल बन जाता है। इस कवच के श्रवण से न केवल संकटों का नाश होता है, बल्कि धन की वृद्धि, व्यापार में सफलता और सर्व कार्य में सिद्धि सहज ही प्राप्त होती है। संपूर्ण श्रद्धा और विश्वास के साथ सुनिए कुलदेवी का यह दिव्य कवच पाठ। श्री कुलदेवी रक्षा कवचम। ओम नमः श्री कुलदेव्यै नमो नमः शुभायै सदा। त्राहि त्राहि जगज्जननी सर्वदुःख विनाशिनी। कुलाचार्य वंदिता त्वं मंत्रतत्त्व प्रकाशिनी। सर्वभयहरा त्वं देवी भक्तानां अभयप्रदा। शूलहस्ता महादेवी चक्रगदाधारिणी। कालीरूपेण रक्ष त्वं कुलजनं समस्तकं। दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता। ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा। गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी। सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले। कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी। रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी। नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी। धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम। सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः। लक्ष्म्यै नमः शुभप्रदे। सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं। यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्री कुलदेव्यै नमो नमः शुभायै सदा। त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी। कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी। सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा। शूलहस्ता महादेवी चक्रगदाधारिणी। कालीरूपेण रक्ष त्वं कुलजनं समस्तकं। दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता। ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा। गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी। सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले। कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी। रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी। नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी। धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम। सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः। लक्ष्म्यै नमः शुभप्रदे। सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं। यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा। त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी। कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी। सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा। शूलहस्ता महादेवी चक्रगदाधारिणी। कालीरूपेण रक्ष त्वं कुलजनं समस्तकं। दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता। ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा। गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी। सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले। कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी। रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी। नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी। धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम। सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः। लक्ष्म्यै नमः शुभप्रदे। सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं। यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा। त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी। कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी। सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा। शूलहस्ता महादेवी चक्रगदाधारिणी। कालीरूपेण रक्ष त्वं कुलजनं समस्तकं। दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता। ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा। गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी। सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले। कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी। रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी। नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी। धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम। सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः। लक्ष्म्यै नमः शुभप्रदे। सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं। यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा। त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी। कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी। सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा। शूलहस्ता महादेवी चक्रगदाधारिणी। कालीरूपेण रक्ष त्वं कुलजनं समस्तकं। दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता। ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः लक्ष्म्यै नमः शुभप्रदे सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा शूलहस्ता महादेवी चक्रगदाधारिणी कालीरूपेण रक्ष त्वं कुलजनं समस्तकं दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः लक्ष्म्यै नमः शुभप्रदे सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा शूलहस्ता महादेवी चक्रगदाधारिणी कालीरूपेण रक्ष त्वं कुलजनं समस्तकं दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी रात्रौ च दिवसा चैव पालय मां सदा निशं। सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम। सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः, लक्ष्म्यै नमः शुभप्रदे, सरस्वत्यै नमः स्तोत्रे, त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं, यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा, त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी, कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी, सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा, शूलहस्ता महादेवी चक्रगदाधारिणी, कालीरूपेण रक्ष त्वं कुलजनं समस्तकं, दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता, ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा, गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी, सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले, कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी, रात्रौ च दिवसा चैव पालय मां सदा निशं, सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी, नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी, धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम, सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः, लक्ष्म्यै नमः शुभप्रदे, सरस्वत्यै नमः स्तोत्रे, त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं, यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा, त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी, कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी, सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा, शूलहस्ता महादेवी चक्रगदाधारिणी, कालीरूपेण रक्ष त्वं कुलजनं समस्तकं, दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता, ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा, गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी, सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले, कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी, रात्रौ च दिवसा चैव पालय मां सदा निशं, सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी, नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी, धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम, सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः, लक्ष्म्यै नमः शुभप्रदे, सरस्वत्यै नमः स्तोत्रे, त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं, यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा, त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी, कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा शूलहस्ता महादेवी चक्रगदाधारिणी कालीरूपेण रक्ष त्वं कुलजनं समस्तकं दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी रात्रौ च दिवसा चैव पालय मां सदा निशं सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः लक्ष्म्यै नमः शुभप्रदे सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। ॐ नमः श्रीकुलदेव्यै नमो नमः शुभायै सदा त्राहि त्राहि जगज्जननी सर्वदुःखविनाशिनी कुलाचार्यवन्दिता त्वं मन्त्रतत्त्वप्रकाशिनी सर्वभयहरा त्वं देवी भक्तानाम् अभयप्रदा शूलहस्ता महादेवी चक्रगदाधारिणी कालीरूपेण रक्ष त्वं कुलजनं समस्तकं दुष्टनाशिनी त्वं देवी कामरूपेण संस्थिता ज्ञानविज्ञानदात्री त्वं मुक्तिदात्री परात्परा गृहशान्तिप्रदात्री त्वं रोगदुःखविनाशिनी सर्वसिद्धिप्रदा देवी नमस्ते भक्तवत्सले कुलसंरक्षिणी देवी प्रेतबाधा विनाशिनी रात्रौ च दिवसा चैव पालय मां सदा निशं सप्तशती स्तुता त्वं च वेदवाणी स्वरूपिणी नमो नमः शिवा त्वं च ब्रह्मविद्या प्रकाशिनी धनधान्यसमृद्धिं देहि आयुः कीर्तिं च सदा मम सन्तानं च वरं देहि कुलदेवी नमोऽस्तु ते। दुर्गे देवी नमो नमः लक्ष्म्यै नमः शुभप्रदे सरस्वत्यै नमः स्तोत्रे त्रिदेवी स्वरूपिणी। एतत् कवचमाख्यातं कुलदेव्याः परं शुभं यः पठेत् श्रद्धया युक्तो लभते सर्वसम्पदः। श्रीकुलदेवी रक्षा कवचं श्रीकुलदेव्यार्पणमस्तु।